बच्चों, मैं आपकी बोर्ड परीक्षा के अभ्यास के लिए संस्कृत का कक्षा 12वीं का हल प्रश्न पत्र भेज रही हूँ। उचित विकल्पम चित्वा लिखत। विद्यालयः पदस्य समास विग्रहः वर्तते। विद्यायाः आलयः। बहुब्रीहि समासस्य उदाहरणम् अस्ति दशाननः। प्रतिदिनं पदे अव्ययीभावः समासः वर्तते। पितरौ पदस्य समास विग्रहः माता च पिता च भविष्यति। अव्ययपदं न अस्ति। यदा कदा तदा यदि न अव्यय है, सुता अव्ययपदं न अस्ति। अधोलिखितेषु अव्ययपदम् अस्ति। इसमें कुत्र अव्ययपद है। रिक्त स्थान पूर्तिं कुरुत। विधाय इत्यस्मिन् पदे ल्यप् प्रत्ययः। गतवान् पदे क्तवतु प्रत्ययः अस्ति। श्रोतुं पदे तुमन् प्रत्ययः वर्तते। कृष्णः अश्वः गच्छति वाक्ये कृष्णः विशेषणपदम्। मृत्तिका मयूरः वाक्ये मयूरः विशेष्यपदम्। अल्पज्ञ एव पुरुषः वाक्ये अल्पज्ञः विशेषणपदम् अस्ति। कपटी सन्यासिन इत्यत्र सन्यासिन विशेष्यपदम् अस्ति। प्रश्न 3 आम न। लतायाः पदे चतुर्थी विभक्ति अस्ति। न। लतायाः पदे षष्ठी विभक्ति है। पंचमी और षष्ठी एक वचन। अवगच्छति पदे अव उपसर्गः अस्ति। आम। निस्सरति पदे निस् उपसर्गः अस्ति। आम। हल्दी घाटी उत्तर प्रदेशे अस्ति। न। हल्दी घाटी राजस्थान प्रदेशे अस्ति। अध्ययने पदे षष्ठी विभक्ति अस्ति। न। धर्मं पदस्य विलोम पदम् अधर्मम् अस्ति। आम। युग्ममेलनं कुरुत। छायेव गुणसन्धिः। आसीत् लङ्लकारः। एकेनापि दीर्घसन्धिः। सत्यान्न व्यञ्जनसन्धिः। प्रहरति लट्लकारः। कोत्र विसर्गसन्धिः। एकपदेन उत्तरं लिखत। त्रिविधं कस्य द्वारं त्रिविधं नरकस्य द्वारम्। दौवारिकस्य निष्ठा केन परीक्षिता? कौरसिंहेन। शर्वरी केन भाति? चंद्रेण। क्रमेलकः पदस्य पर्यायपदम् उष्ट्रः। नृपः पदस्य पर्यायपदम् राजा। शर्वरी पदस्य विलोम पदम् अहन् दिवा दिवसः इत्यादि कुछ भी लिख सकते हैं। शर्वरी का अर्थ होता है रात्रि। नरके अशुचौ के पतन्ति। अनेक चित्त विभ्रांताः मोहजाल समावृताः कामभोगेषु प्रसक्ताः जनाः नरके अशुचौ पतन्ति। रविः रसं किमर्थम् आदत्ते? रविः सहस्रगुणम् उत्सृष्टुं रसम् आदत्ते। लक्ष्मणेन किं कर्तुं निश्चयः कृतः? लक्ष्मणेन लोकं युवतीरहितं कर्तुं निश्चयः कृतः। जगतः क्षयाय के प्रभवन्ति? जगतः क्षयाय नष्टात्मानः अल्पबुद्धयः अहिताः उग्रकर्माणः प्रभवन्ति। कः भोजस्य जन्मपत्रिकां निर्मितवान्? ज्योतिःशास्त्रपारङ्गतः ब्राह्मणः भोजस्य जन्मपत्रिकां निर्मितवान्। केषां समाजे अपण्डितानां मौनं विभूषणम्। पंडितानां समाजे अपण्डितानां मौनं विभूषणम्। हल्दी घाटी केषां स्थली अस्ति? हल्दी घाटी चकितचेतकचक्रमाणां कुटिलकुन्तपराक्रमाणां प्रियतमाप्यसुतो अमराणां नरपामराणां भयकरी स्थली अस्ति। शिवगणाः कीदृशाः आसन्? शिवगणाः विश्वासपात्राः आसन्। वेदाः कति सन्ति? तेषां नामानि कानि? वेदाः
चत्वारः सन्ति। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः। पिकालिगीतः किमिव मातुः पूजनं करोति। पिकालिगीतः पंचोपचारम् एव मातुः पूजनं करोति। प्रश्नपत्रे समागतान् श्लोकान् विहाय एकं श्लोकं लिखत पाठ्यपुस्तकात्। अधोलिखितेषु वाक्येषु कः कं प्रति कथयति इति लिखत। अहं न कस्यापि संकेतैः नर्तितुं पारयामि। मदालसा कुण्डलां प्रति कथयति। रोदितव्ये काले सौमित्रेणां धनुर्गृहीतं सीतारामं प्रति कथयति। एनामुद्दिश्य देवतानां प्रणामः क्रियते। सीतारामं प्रति कथयति। द्वयोः वाक्ययोः रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कुरुत। सः प्रजानामेव पुत्यर्थं बलिम् अग्रहीत्। सः प्रजानामेव पुत्यर्थं किम् अग्रहीत्। सिन्धुलः राज्यं मुञ्जाय अयच्छत्। सिन्धुलः राज्यं कस्मै अयच्छत्। मूर्तिमती हल्दीघाटी जयति। कीदृशी हल्दीघाटी जयति। किरातार्जुनीयं कस्य रचना अस्ति। अस्मिन् कति सर्गाः सन्ति। किरातार्जुनीयं भारवेः रचना अस्ति। अस्मिन् 18 सर्गाः सन्ति। चम्पूकाव्यस्य परिभाषां लिखत। गद्यपद्यमयं काव्यं चम्पूरिति अभिधीयते। गद्य पद्य के मिश्र काव्य को चंपू काव्य कहते हैं। दंडिना उक्तम मिश्राणि नाटकादीनि तेषामन्यत्र विस्तरः गद्य पद्यमयी काचित् चंपूरित्यपि विद्यते। उदाहरणानि मदालसा चंपू, नल चंपू, यशस्तिलक चंपू, रामायण चंपू इत्यादि। युग्ममेलनं कुरुत। कोऽपि चत्वारः। कालिदासः मालविकाग्निमित्रं, विष्णुशर्मा पंचतंत्रं, भवभूतिः मालतीमाधवं, बाणभट्टः हर्षचरितं, श्रीहर्षः खंडन खंडन खाद्यम। खंड क में कवियों के नाम हैं और ख में उनकी रचनाओं के नाम हैं। गद्यांश पर आधारित प्रश्नोत्तर। काभ्याम न प्रमदितव्यम, देवपितृकार्याभ्यां न प्रमदितव्यम। कानि कर्माणि सेवितव्यानि, यानि अनवद्यानि कर्माणि तानि सेवितव्यानि। कानि उपास्यानि सन्ति, यानि अस्माकं सुचरितानि तानि त्वया उपास्यानि सन्ति। प्रश्न 16 का 8वां वाला गद्यांश। भोजः कस्य पुत्रः आसीत्। भोजः सिन्धुलस्य पुत्रः आसीत्। धाराराज्ये कः राजा प्रजाः पर्यपालयत्। धाराराज्ये सिन्धुलसंज्ञो राजा प्रजाः पर्यपालयत्। सिन्धुलः किं विचार्यामास। सिन्धुलः विचार्यामास यदि अहं राज्यलक्ष्मी भारधारण समर्थं सहोदरम् अपहाय राज्यं पुत्राय प्रयच्छामि तदा लोकापवादः भविष्यति। पद्यांश पर आधारित प्रश्न। पिकालिगीतिः किमिव मातुः पूजनं करोति। पिकालिगीतिः पंचोपचारम् एव मातुः पूजनं करोति। कस्याः पंचोपचार पूजनं करोति। मातुः पंचोपचार पूजनं करोति। मातुः पदे विभक्तिः वर्तते। मातुः पदे षष्ठी विभक्तिः वर्तते। रघुकुले किं नाम राजा अभवत्। रघुकुले मनुर्नाम राजा अभवत्। मनीषिणां माननीयः कः आसीत्। मनीषिणां माननीयः वैवस्वतो मनुः आसीत्। मनुः केषाम् आद्यः आसीत्। मनुः महीक्षिताम् आद्यः आसीत्। प्रश्न 18। एक शरीर संक्षिप्ता का रक्षितव्या। एक शरीर संक्षिप्ता पृथ्वी रक्षितव्या। कः परित्रातव्यः। महाराजः परित्रातव्यः। परित्रायतां कुमारः इति कः अवदत्।
परित्रायतां कुमारः इति काञ्चुकीयः अवदत्। प्रश्न 18 का अथवा कः तुरीयाश्रम सेवी अस्ति? सन्यासी तुरीयाश्रम सेवी अस्ति। आत्मानम् अपरिचाययन्तोऽपि के प्रवेष्टव्याः? आत्मानम् अपरिचाययन्तोऽपि सन्यासिनो ब्रह्मचारिणः पंडिताः स्त्रियो बालाश्च प्रवेष्टव्याः। दौवारिकः कं कठोरभाषणैः तिरस्करोति? दौवारिकः सन्यासिनं कठोरभाषणैः तिरस्करोति। प्रदत्तशब्दैः रिक्तस्थानपूर्तिं कुरुत। वैवस्वतो मनुर्नाम माननीयो मनीषिणाम्। यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः। एकेनापि सुपुत्रेण विद्यायुक्तेन साधुना। पुरा धाराराज्ये सिन्धुल संज्ञो राजा आसीत्। इसके बाद प्रश्न 20 गद्यांशं पठित्वा प्रश्नानाम् उत्तराणि संस्कृत भाषायां लिखति। यह पठित है। पहला प्रश्न संसारे अनेके विकाराः कथं जायन्ते? संसारे अनेके विकाराः अज्ञानात् जायन्ते। दुःखानां मूल कारणं किम्? दुःखानां मूल कारणम् अज्ञानम्। के उपद्रवाः अस्मान् पीडयन्ति? हिंसा भ्रष्टाचारादयः उपद्रवाः अस्मान् पीडयन्ति। गद्यांशस्य उचित शीर्षकं लिखत। अब इस गद्यांश के आधार पर शीर्षक लिखना है। अज्ञानम, अशिक्षा या दुःखानां मूल कारणम अज्ञानम इत्यादि आप कोई भी शीर्षक लिख सकते हैं जो इस गद्यांश के आधार पर उचित है। अज्ञानात् पदे का विभक्ति अस्ति? अज्ञानात् पदे पंचमी विभक्ति अस्ति। प्रश्न 21 प्रदत्त शब्दैः अनुच्छेद लेखनम कथा लेखनम वा कुरुत। एक अनुच्छेद अथवा एक कहानी दी गई है जिसमें कुछ रिक्त स्थान है, शब्द दिए गए हैं, उन्हीं के आधार पर आपको उस कहानी को अथवा अनुच्छेद को पूर्ण करना है। भारते षट् ऋतवः भवन्ति तेषु वसन्तः ऋतुराजः कथ्यते। चैत्रे वैशाखे च मासे वसन्तः भवति। वसन्तौ द्वौ प्रमुखौ उत्सवौ भवतः। वसन्तोत्सवः होलिकोत्सवः च। वसन्तोत्सवे सर्वत्र प्रमोदो भवति। नराः नार्यश्च सर्वत्र गायन्ति नृत्यन्ति च। होलिकोत्सवः फाल्गुन मासस्य पूर्णिमायां भवति। हर्षातिरेकेण नराः नार्यः युवानः वृद्धाः बालकाश्च प्रसन्नाः भवन्ति। इसके अथवा में एक कहानी का कुछ अंश दिया गया है जो आपकी पाठ्यपुस्तक से ही है। भोज विषयिणीम इमां भविष्यवाणीं निशम्य मुञ्जो विच्छाय वदनो अभूत्। ततो राजा ब्राह्मणं संप्रेष्य निशीथे शयनम् आसाद्य व्यचिन्तयत् यदि राजलक्ष्मीः भोजकुमारं गमिष्यति तदाहं जीवन्नपि मृतः। ततश्च अभुक्त एव सः एकाकी किमपि चिन्तयित्वा बङ्गदेशाधीश्वरं वत्सराजं समाकारितवान्। वत्सराजश्च धारानगरीं सम्प्राप्य राजानं प्रणिपत्योपविष्टः। इसके लिए आपको सभी पाठ की कहानियों को अच्छी तरह से पढ़ना पड़ेगा, तो आपको ये बन जाएगा। प्रश्न 22 शुल्क मुक्त्यर्थम एकं प्रार्थनापत्रं स्वप्राचार्यस्य कृते संस्कृत भाषायां लिखत अथवा स्वमित्रं प्रति एकं निमंत्रण पत्रं संस्कृत भाषायां लिखत। प्राचार्य के लिए आवेदन पत्र अथवा मित्र को पत्र संस्कृत भाषा में लिखना है और व्याकरण की शुद्धता का ध्यान रखना है। एकस्य कवेः परिचयं लिखत। भवभूतिः भारविः बाणभट्टः श्रीहर्ष महाकविः भासः। आपको इन चारों पांचों में से एक कवि का परिचय लिखना है, उनकी रचनाएं, भाषा शैली। आवेदन पत्र अथवा कवि परिचय लिखते समय आपको मात्राओं की शुद्धता का विशेष ध्यान रखना चाहिए। आप इस प्रश्न पत्र को पूरी अच्छी तरह से सभी उत्तरों को याद कर लें और अच्छे अंक प्राप्त करें। जयतु संस्कृतम जयतु भारतम।